प्रशान्तश्वापदाकीर्णं मुनिशिशोभशोभितं तस्तोकं शिशकालं च मुनिनाथेन सत्कृतः यदच्छेदच्छलितरन् तस्मिन् मुनिगराश्रमे सोचिन्तयत्तदा तत्र ममत्वाकृष्टचेतनः मत्पूर्वे पालितं पूर्वं मया हीनं पुरं विदत् मत्प्रीतिस्तै असत्प्रीति कर्मदः पाल्यते न वा न जाने सम्प्रदानो मे सुरहस्ति मम वैरिं वशं यादा कान् भोगान्युपगच्छति यो ममानुगता नित्यं प्रसादधनभोजनैः अनुवृत्तिं ध्रुवं तेज्य कुर्वन् गण्यमहीभृताम् असम्यक् क्रयशीलैस्तैः कुर्वन्ति सततं व्ययम् सञ्जितशोधिदुःखेन क्षयं कोशो गमिष्यति एतच्चार्यच्च सततं चिन्तयामास पार्थिवः तत्र विभ्रासमाभ्यासे वैशमेकं ददर्श सः सपृष्टस्तेन कश्चम्बो